अथातस्तर्पणपुटपाकविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः नयने ताम्यतिस्तब्धे शुष्के रुक्षे भिघातिते वातपित्तातुरे जिह्मे शीर्णपक्ष्माविलेक्षणे कृच्छोन्मीलशिरा हर्षशिरोत्पाततमोऽर्जुनैः स्यन्दमन्थान्यतो वातवातपर्यायशुक्रकैः आतुरेशान्तरागाश्रुशूलसंरम्भदूषिके निवाते तर्पणं योज्यं शुद्धयोर्मूर्धकाययोः काले साधारणे प्रातः सायं वोत्तानशायिनः यवमाशमयीं पालीन् नेत्रकोशाद्बहिः समां चान्दृढां कृत्वा यथा स्वं सिद्धमावपेत् सर्पिर्निमीलिते नेत्रे तप्ताम्बुप्रविलायितम् नक्तान्ध्यवाततिमिरकृच्छ्रबोधादिके वसाम् आपक्ष्माग्रातथोन्मेषं शनकैस्तस्य कुर्वतः मात्रा विगणयेत्तत्र वर्त्मसन्धिसिता सते दृष्टौ च क्रमशो व्याधौ शतन्त्रीणि च पञ्च च शतानि सप्त चाष्टौ च दशमन्थे दशानिले पित्ते षट्स्वस्थवृत्ते च बलासे पञ्चधारयेत् कृत्वा पाङ्गे ततोद्वारं स्नेहं पात्रे निगालयेत् पिबेच्च धूमन्नेक्षेतव्योमरूपं च भास्वरम् इत्थं प्रतिदिनं वायौ पित्ते त्वेकान्तरं कफे स्वस्थे च ह्यन्तरं दद्यादातृप्तेरिति योजयेत् प्रकाशक्षमता स्वास्थ्यं विशदं लघुलोचनम् तृप्ते विपर्ययो तृप्तेति तृप्ते श्लेष्मजारूजः स्नेहपीता तनुरिवक्लान्ता दृष्टिर्हि सीदति तर्पणानन्तरं तस्मादृग्बलाधानकारिणम् पुटपाकं प्रयुञ्जीतपूर्वोक्तेष्वेव यक्ष्मसु सवाते स्नेहनश्लेष्मसहिते लेखनो हितः दृग्दौर्बल्ये निलेपित्ते रक्ते स्वस्थे प्रसादनः भूषयप्रसहानूपमेदो मज्जवसामिषैः स्नेहनं पयसा पिष्टैर्जीवनीयैश्च कल्पयेत् मृगपक्ष्यकृन्मांसमुक्तायस्ताम्रसैन्धवैः स्रोतोजशङ्खफेनालैर्लेखनं मस्तु कल्कितैः मृगपक्ष्यकृन्मज्जवसान्त्रहृदयामिषैः मधुरैः सघृतैस्तन्यक्षीरपिष्टैः प्रसादनम् बिल्वमात्रं पृथक्पिण्डं मांसभेषजकल्कयोः उरुबूकवटाम्भोजपत्रैः स्नेहादिषुक्रमात् वेष्टयित्वा मृदालिप्तं धवधन्वनगोमयैः पचेत्प्रदीरज्ञाभं पक्वन्निष्पीड्य तद्रसम् नेत्रे तर्पणवज्याच्छतं द्वे त्रीणि धारयेत् लेखनस्नेहनान्त्येषु कोष्णौ पूर्वौ हिमोपरः धूमपोऽन्ते तयोरेव योगास्तच तृप्तिवत् तर्पणं पुटपाकञ्चनस्यानर्हेण योजयेत् यावन्त्यहानियुञ्जीतद्विस्ततो हितभाग्भवेत् मालतीमल्लिकापुष्पैर्बद्धाक्षो निवसेन्निशाम् सर्वात्मना नेत्रबलाय यत्नं कुरुवीतनस्याञ्जनतर्पणाद्यैः दृष्टिश्च नष्टा विविधं जगच्च तमोमयं जायत एकरूपम् इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने तर्पणपुटपाकविधिर्नाम 24